अस्य श्रीरुद्राध्याय प्रश्न महामंत्रस्य अघोर ऋषिः अनुस्तुप्यन्दः संकर्षणमूर्तिस्वरूपो यो सावादित्यः परमपुरुषस एष रुद्रो देवता नमः शिवायेति बीजं च वतरायेति शक्तिः महादेवायेति कीलकं श्री सांब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः ओम दर्शपूर्णमासात्मने तर्जनीभ्यां नमः ओम चातुर्मासात्मने मध्यमाभ्यां नमः ओम निरूढ़पद्मन्धात्मने अनामिकाभ्यां नमः ओम ज्योतिस्तोमात्मने कनिष्ठिकाभ्यां नमः ओम सर्वतत्त्वात्मने करतलकरपृष्ठाभ्यां नमः ओम अग्निहोत्रात्मने हृदयाय नमः ओम दर्शपूर्णमासात्मने सरसे स्वाहा ओम चातुर्मासात्मने शिखाय वषटो ओम निरूढ़पद्मन्धात्मने कवचाय हूं ज्योतिषोमात्मने नेत्रत्रयाय वषटोम सर्वकर्तात्मने अत्राय फटोम भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपाताल नमस्तरान्तभवन ब्रह्माण्डमा विस्फुरत् ज्योतिः स्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवन्तामृतः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकां जपेत् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रो विशिञ्चेच्छिवं ब्रह्माण्डव्याप्तदेहापचितहिमरुचा भासमानाभुजङ्गैः कण्ठे कालः कपर्धाकरतशशिकलाच्छण्डकोदण्डहस्ताः प्रक्ष्या रुद्राक्षमाला सुललितवपुषस्यां भवामूर्तिवेदाः रुद्राश्रे रुद्रसूक्तप्रकटितविभवान् प्रयच्छन्त सौख्यम् ओम शं मे मयच्च मे प्रियं च मे नुकामच्च मे कामच्च मे सौमनसच्च मे भद्रञ्च मे छेजच्च मे भसच्च मे यशच्च मे भगच्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेपच्च मे धृतच्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे सेरञ्च मे रयच्च मरुतं च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुच्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे सैनञ्च मे सोषा च मे सुदृञ्च मे ओं शान्ति शान्ति शांति। ओम नमो भगवते रुद्राय नमस्ते रुद्रमण्यवतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां मुतते नमः या तैषु शिवतमा शिवं बभुवते धनुः शिवाक्षरं या यातनतया नो रुद्रमुडया या ते रुद्रशिवातरूरघोरापापकाशिनी तया नस्तनुवाचन्त मया गृह्यन्ताभिचाकसेः यामिषुं गृह्यन्त हस्तेऽभिवर्षस्तवे शिवां गिरित्रतां कुरु माहि गुंसे पुरुषं जगत् शिवेन वचसात्पा गिरिचाच्छावदामसे यधानः सर्वमिज्जगदश्वगं सुमनाथत् अध्यवोच चतुर्विभक्ता प्रथमो दैव्योभिषक् अहीकिच्च सर्वाङ्गं वयं सर्वाचयातु धान्यः असौ यस्ताम्रो अरुणवत भभ्रुस्वमङ्गलः एचे माकं रुद्रा अभितोदिसुसिता सहस्रसो वैशाखं घेडखेमखे असौ यो सर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतान् चतुष्टो मृयातिरः नमो अस्तु नीलग्रीवाय सहस्राष्ट्राय मीढुषे अधो ये अस्य सत्त्वानो हम तेभ्यो करं नमः प्रमुख धर्म नत्यमुभयोरात्मयोर्जां याच्यते हस्तैषवापराता भगवोपपा अवतच्य धनुश्चकं सहस्राष्ट्रशते सुधे निषेध्य शल्यानां मुखाशिवो नच्चमना भव विद्यं धनुः कपर्धिनो विचल्यो बाणवाकुम् उत अनेशन्यस्तेषव आभुरस्य शङ्गरिः याते हेतिर्मे हृष्टमहस्ते भगवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय न तथाय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तनधन्वने परिते धन्वनो हेतिरस्मान् प्रणुक्तु विश्वतः अधो येषु तिस्तभारे अस्मन्निदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ने दिशां च पतये नमो नमो वृक्षेभ्यो वरिकेशेभ्यः पशूनां पतये नमो नमः सत्त्वङ्विराय त्रिशीवते पदीनां पतये नमो नमो भवृचाय जिद्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेच्च जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणां पतये नमो नमः चूताय घण्टाय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो बुद्धैर्घो क्षाय कन्धैते पत्तीनां पतये नमो नमः कृष्णवेताय धावते सत्पनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमः ककुभाय निषङ्घने तेनानां पतये नमो नमः निषङ्घने श्रुतिमते तस्कराणां पतये नमो नमो वङ्कते परिवङ्कते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो नमस्तिका विभूति गागं सद्भो मुत्ततां पतये नमो नमो सिमब्जो नक्तं चरद्भयप्रकृन्तानां पतये नमो नमः उष्णीशिनीगिरिचराय कुरुञ्चानां पतये नमो नमः स्मर्जो धन्वाविभ्यक्ष वो नमो नमो आतन्वानेभ्यः प्रतिरथानेभ्यक्ष
वो नमो नमः आयुष्यद्भो विश्रुजग्भ्यश्च वो नमो नमो यज्ञो विद्युद्भ्यश्च वो नमो नमः सीनेभ्यश्च यानेभ्यश्च वो नमो नमो स्वभज्यो जाग्रद्भश्च वो नमो नमो तिक्तभ्यो दावद्भश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमहाव्यादिनीभ्यो विविज्ञङ्क्तेभ्यश्च वो नमो नमो गुणाभ्यस्त्रुघुंहतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महाज्वैक्ट्रुलकेभ्यश्च वो नमो नमो रदिभ्यो रदेभ्यश्च वो नमो नमो रदेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो शत्रुभ्रक्षुभ्रहीतृभ्यश्च वो नमो नमो सक्तभ्यो रथकारेभ्यश्च वो नमो नमः क्रालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमो इषुकृभ्यो धन्वकृभ्यश्च वो नमो मृगयुभ्यश्च निभ्यश्च वो नमो नमः पतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्धिने च व्युक्तकेचाय च नमः सहस्राष्ट्राय च शतधन्वने च नमो गिरीशाय च शिपिविष्ठाय च नमो मेढुष्टमाय चेषुमते च नमो हर्ष्वाय च वामनाय च नमो बृहते च वर्षेय च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आचवे च जिराय च नमः शैग्ध्याय च चेभ्याय च नमः ऊर्म्याय च वत्मन्याय च नमः सोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः वर्वर्याय च खल्याय च नमः लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुचेनाय च सुरधाय च नमः सूराय च वविन्दते च नमो वर्मिने च वरूधिने च नमो भिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निचङ्गने च सुदिमुते च नमः श्रीक्लेशवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्साय च नमः काट्याय च नीप्याय च नमः सूज्याय च सरस्याय च नमो नाज्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युक्त्याय च नमः येढ्याय च तप्याय च वाच्याय च निष्प्रियाय च वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो घन्त्रे च घनीयसे च नमो वृक्षेभ्यो अर्केशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः चेद्याय च कौल्याय च नमः पाद्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः चट्पाय च फेन्याय च नमः शिखस्याय च प्रवाक्ष्याय च नमः हिरिण्याय च प्रपज्याय च नमः किकुंसिलाय च शयनाय च नमः कपर्धिने च पुनस्तये च नमो गोष्ठाय च गौख्याय च नमः तल्पाय च गेभ्याय च नमः काट्याय च गंभरेस्ताय च नमो हृदयाय च निवेश्वाय च नमः पागुंसंयाय च रजस्याय च नमः शुक्राय च हर्षाय च नमः लोप्याय चोलप्याय च नमः भूर्जाय च सूर्याय च नमः पर्णाय च पर्णसेज्याय च नमो भगुरमाणाय च भिघ्नते च नमः आखिरते च प्रखिरते च नमो भक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छेदकेभ्यो नमो विचन्वत्केभ्यो नमः निर्गतेभ्यो नमः मीवत्केभ्यः द्रपेयन्दसस्पते दरुद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा भेद्मा रोमो येषां किञ्चनाममत जाते रुद्रशिवा तनुशिवा विश्वाह भेषसे शिवा रुद्रस्य भेषसे तया नो मृडजैवते इमागुं रुद्राय तपसे कवर्धिने क्षयद्भीराय प्रवरामहे मतिं यथा नश्यमसद्विपदे चतुष्पते विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रोतरो मयस्कुते क्षयद्भीराय नमसा विधेमते यच्चञ्चयोच्चमनुराय जयपिता तदस्य श्यामतन रुद्र प्रणीतौ मानो महान्तमुतमानो अद्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वदीः पितरं मोतमातरं प्रियामानः सन्वः रुद्ररीर्षः मानस्तोकेतन ये मान आयुषे मानो गोषु मानो अश्वेषु दीर्षः वीरान् मानो रुद्रभामितो वदीर्घविष्मन्तो नमसा विधेमते आराते गोघ्नौतपूरुषग्ने क्षयद्भीराय सुम्नमस्मेते अस्तु रक्षाचनो अधिचदेव ब्रूह्यदा च नश्चर्म यश्चद्विपर्राः तु हि स्तुतं गर्तसरं युवान्
బాణం మృగం న భీమముపహప్నముగ్రం వృడాచరిత్రే రుద్రస్తవానో అన్యంతే అత్మన్నివపంతు సేనాః పరిణో రుద్రస్య హేతిర్వనుక్తు పరిత్వేషస్య దుర్మతిరఘాజో హవశ్చిరామహవద్భస్తనుష్వమీధ్వస్తోకాయతనయాయ మృఢయ మీరుష్టమ శివతమ శివో నత్సుమనాభవ పరమే వృక్షాయుధం నిధాయ కృత్తింగసాన ఆచర పినాకం బిభ్రదాగహి వికిరిద విలోహిత నమస్తే అస్తు భగవః యాస్తే సహస్రకం హేతయోన్యమత్మన్నివపంతు తాః సహస్రాణి సహస్రతా బాహుభోస్తవ హేతయః తాసామీశానా భగవః పరాచీనాముకాకృతి సహస్రాణి సహస్రసో ये रुद्रादिभूम्यां ते शाकुं सहस्रयोजनेव धन्वानि तन्मसि अस्मिन्मखच्चर्नवेन्तरिक्षे भवाधि नीलग्रीवासिति घण्टाचर्वा अधक्षमाचराः नीलग्रीवासिति घण्टादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु सत्विङ्गिरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशकासः कपर्धिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदाम्बद्रक्षय ऐलवृतायव्युदः ये तीर्थानि प्रचरन्ति स्वकावन्तो निचङ्गनः ये एतावन्तस्य भूजाकुं सच्च दिशो रुद्रावितस्तिरे ते शाकुं सहस्रयोजनेव धन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेद्दशोदे चेद्दशोर्धास्तेभ्यो नमस्ते नो मृडयन्तु तेयं दिक्ष्मो यक्षनं वेष्टितं नो जम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ये रुद्रो अग्नं यो अप्सु यवोषधीषु ये रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टिः यस्विषस्तु धन्वायो व्यस्वश्च क्षयति भेषजश्च यक्ष्वामघेसौ मनसाय रुद्रं नमो विद्देवमसुरं दुवत्स्व अयं मे खत्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवा विमर्शनः एते सहस्रमयुतं वाचा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मयया सर्वानवयजामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां गन्धिरसि रुद्रो मा विशान्तकहरेरान्नेनाव्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम मृत्युर्नक्षक्तायुर्वर्धताम् ॐ शान्ति शान्ति शान्तिः।